वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनवेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमो नमः अक्षतल्वाष्टोन्नवतविशाचाय ते पुंबारकाः येषां निविरोधेन ब्रह्मकर्मसमारभेदस्याः पराभवनादंवत्सरे वसुन्धरतो चैत्रमासे शुक्लपक्षाद्याः दशम्यां वासरः वासरस्थो स्थिरवासरे शुभवासरे शुभनक्षत्र शुभयोगशुभकरणे मङ्गलविशेषणविशिष्टायामस्य नूतनवाहनदेवताभ्यो नमः येन देवाः पवित्रेण जातवेदा जगन्जापुनातो सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भवं विश्वं नारायणनन्दमव्ययं कविगं समुद्रेन्दं विश्वशम्भुवं पद्मकोशप्रतीकाशकं हृदयं चाप्यधोमुखम् अतो निष्ठ्याविदस्यां दे तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चर् विश्वतामुखः सोऽग्रगुर्वजन्दिष्ठन्नाहार मजरः कविः स्वन्दावयदि स्वन्देहः महापादतलमस्तका तस्य मध्ये वह्निशिखा भास्यत्यनोपमा तस्याः शिखाया मध्ये मे कामश्च मे सौमनसश्च मे भद्रश्च मे श्रेयश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे లోపల గణపతికి చూపించారా सनः परिषदति दुर्गाणि विश्वा नाभिः वीर्यं करवावहै पस्पो कुंकुम चल्लंడి బొట్టు పెట్టండి తేజస్వి నావధీతమస్తు మహావిద్విషావహై ఓం శాంతి శాంతి పుష్పదోపదీపోత్తరాభరణాద్యంకారాः సర్వోపచారాः మంగళాశాసనపరేర్మనాజ అజాఢ్యం వాక్పటుత్వం చ హనుమత్స్మరణాత్ భవేత్ वेदवेद्ये वरे वंशे जाते दशरथात्मजे वेदाः प्राचेदसादासीत् साक्षात् रामायणात्मना चरितं रघुनाथस्य शतकोटि प्रविस्तरम् एकैक जय श्री राम।